शुकतुण्डछवि सवितुश्चण्डरुचेः पुण्डरिकवनबन्धोः मण्डलमुदितं वन्दे कुण्डलमाखण्डलाशायः यस्योदयास्तसमये सुरमुकुटनिघृष्टचरणकमलोऽयं कुरुतेऽञ्जलिं त्रिनेत्राः स जयति धाम्नां निधिः सूर्याः उदयाचलतिलकाय प्रणतोऽस्मि विवस्वते ग्रहेशाय अम्बरचूडमणये दिग्वनिता कर्णपुराय जयति जनानन्दकरः करनिकरनिरस्ततिमिरसङ्घातः लोकालोकाः कमलारुणमण्डलः सूर्यः प्रतिबोधितकमलवनः कृतघटनश्चक्रवाकमिथुनानां दर्शितसमस्तभुवनाः परहितनिरतो रविः सदा जयति अपनयतु सकलकलीकृतमलपटलं सुतप्तकनकाभः अरविन्दवृन्दविघटनपटुतर किरणोत्कराः सविता उदयाद्रिचारुचामर हरितहय कुपरिहतरेणुराग हरितहय हरितपतिकर गगनाङ्गनदीपदनमस्ते उदितवति त्वयि विकसित मुकुलीयति समस्तमस्तमितबिम्बे नह्यन्यस्मिन् दिनकरशकलं कमलायते भुवनम् जयति रविरुदयसमये बालातपाः कनकसन्निभो यस्य कुसुमाञ्जलिरिव जलधौ तरन्ती रथसप्तयः सप्त आर्याः साम्बपुरे सप्त आकाशाप्तपिता भुवि यस्य कण्ठे गृहे वापीन स लक्ष्म्या विजुज्यते आर्याः सप्त सदा यस्तु सप्तम्यां सप्तधा जपेत तस्य गेहं च देहं च पद्मा सत्यं न मुच्यति निधिरेष दरिद्राणां रोगिणां परमौषधम् सिद्धिः सकलकार्याणां गाथेयं संस्मृता रवेः इति श्री याज्ञवल्क्यकृतं सूर्यार्यास्तोत्रं सम्पूर्णम्।